वह्नां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुरुष पृथ्वी बहुला न उर्वी भवातोकायतनया यशय्यो विश्वानि नो दुर्गः जातवेदस्सिन्धन्ननावादुरितानि प्रवशी अग्ने अत्रिवन्मनसा गृहाणोऽस्माकं भोज्यविता तनूनां कृतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमाक्षतस्तात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिकमेढ्यो अध्वरेषु सनाश्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयः स्वास्मभ्यं च सौभगमानिरसा गोभिर्जुष्टमहिजोनिषक्कन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इममादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्।